इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुनीलः जोशी। आदौ मुख्यवार्ताः। राष्ट्रम् अद्य बिरसा मुण्डा जयन्तीं जनजातीय गौरव दिवस रूपेण परिपालयति। बिरसा मुण्डा वर्येण देशस्य स्वतंत्रता संग्रामे एकं स्वर्णिम नाम लिखितम्। प्रधानमन्त्री झारखण्डस्य रांच्यां बिरसा मुण्डा संग्रहालयं उद्घाटितवान्। प्रधानमन्त्री भोपाले जनजातीय गौरव दिवस महासम्मेलनं सम्बोधितवान्। जनजातीय समुदायस्य कल्याणाय नैके पादक्षेपाः उत्थापयिष्यन्ते। प्रधानमन्त्री नरेन्द्रमोदी अद्य भोपालस्य नवविकसितस्य रानी कमलापति रेलस्थासनस्य अपि उद्घाटनं कृतवान्। सर्वोच्चन्यायालयेन केन्द्रं राज्याणि च कर्मकराणां वर्क फ्रॉम होम इति गृहतः कार्यकरणं विषये विचार विमर्शनार्थं निर्दिष्टानि। कृषकाश्च प्रोक्ता यत् ते एनसीआर इति राष्ट्रिय राजधानी क्षेत्रे यावत् प्रदूषणं न अल्पी भवति तावत् कृषिभूमेः पराली इति धान्यस्त्रीणान् नैव प्रज्वालयन्त् इति। केरले अतिवृष्टिकारणेन जनजीवनं प्रभावितम्। ऋतुविज्ञान विभागेन राज्यस्य षड् जनपदेष् ऑरेंज अलर्ट इति सुरक्षा संचेतना प्रख्यापिता। देशे अधुना यावत् चतुस्त्रिंशत् लक्षाधिक द्वादशोत्तर एककोटितः अधिकानि कोविड रोधी सूच्यौषधानि वितरितानि। राष्ट्रिय स्वास्थ्यता परिमिति प्रतिशतं 10.26 जाता। अपि च क्रीडायाम्। ऑस्ट्रेलिया दलेन दुबई मध्ये क्रीडितायां 20-20 विश्वचषकीय क्रिकेट स्पर्धायां न्यूजीलैंड दलं पराजितम्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीम् अपि पूर्णतः न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यम् एव स्वीकुर्वन्तु। अनवधानतां नैव आचरन्तु। सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुख नासिकावरकं धारयन्तु। सामाजिकदूरतां परिपालयन्तु। पाणिपादं च यथा समयं प्रक्षालयन्तु। औषधम् अपि सावधानतापि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री श्रीनरेन्द्रमोदी अद्य भोपाले भगवतः बिरसा मुण्डा वर्यस्य जन्मजयन्ती अवसरे राष्ट्रिय जनजातीय गौरव दिवसस्य शुभारम्भं कृतवान्। अमुना जनजातीय समुदायेभ्यः खाद्यान्नं भवतां द्वारेषु सहिताः भूरि कल्याणकरयोजनाः अपि प्रारब्धाः। अस्मिन् अवसरे मुख्यमन्त्री शिवराजसिंह चौहानः उक्तवान् यत् एषः केवलम् एकः कार्यक्रमः एव नास्ति, अपि तु राज्यस्य जनजातीय समुदायस्य सशक्तीकरणस्य अभियानम् अस्ति। अमुना उक्तं यत् जनजातीय संस्कृतिः परम्पराश्च संरक्षितुं प्रोत्साहयितुं च एकः महत्वपूर्णः प्रयासः अस्ति। प्रधानमन्त्री उक्तवान् यत् एषः समयः स्वदेशीयजनान् प्रति अधिकसमावेशीभवनस्य तेषां विशिष्टतायाः उत्सवाचरणस्य च अस्ति। राष्ट्रेण निश्चितं यत् स्वाधीनतायाः अमृतमहोत्सवस्य अवसरे जनजातीयपरम्पराणां तेषां वीरतायाः गाथानां च कृते अपि भव्यम् अभिज्ञानं दास्यते। श्रीमोदी उक्तवान् यत् भगवतः बिरसा मुण्डा वर्यस्य जयन्ती नवम्बर मासस्य 15 जनजातीय गौरव दिवस रूपेण परिपालनस्य ऐतिहासिकः निर्णयः कृतः अस्ति। अस्मिन् अवसरे जनजातीय विषयाणां केन्द्रीय मन्त्री अर्जुन मुण्डा, केन्द्रीय संस्कृति मन्त्री किशन रेड्डी, झारखण्डस्य राज्यपालः रमेश बैसः, मुख्यमन्त्री हेमन्त सोरेनः च उपस्थिताः आसन्। प्रधानमन्त्री श्रीनरेन्द्रमोदी अद्य उक्तवान् यत् देशस्य जनजातीय स्वतन्त्रता सेनानीभिः अस्मितायाः आत्मनिर्भरतायाश्च सिद्धान्तेष् आधारितस्य प्रगतिशील भारतस्य कल्पना विहिता आसीत्। श्रीमोदिना सर्वे जनाः आग्रहिताः यत् ते भारतीय गौरवस्य रिक्थस्य च वर्धनार्थं कार्यं कुर्युः। रांचीनगरे बिरसा मुण्डा स्वतन्त्रता सेनानी संग्रहालयस्य अन्तर्जालीय माध्यमेन उद्घाटनस्य अनन्तरम् अमुना उक्तं यत्
कामं भगवान बिरसा मुंडा दीर्घायु पर्यन्तं जीवितः नाभूत् किन्तु अमुना निज जीवनेन एव आगामी नव्यपीठिकायाः संततयः प्रेरिताः सन्ति। प्रधानमंत्री उक्तवान् यत् भगवान बिरसा मुंडा निजं जीवनं देशस्य स्वतंत्रता संग्रामार्थं रिक्तरक्षणार्थं संस्कृति संवर्धनार्थं च समर्पितवान्। श्रीमोदी उक्तवान् यत् बिरसा मुंडा निज जीवनस्य एकं दीर्घभागं स्वीय समुदायस्य भ्रातृ भगिनी बालकैः साकं यापितवान्। तेषां सुख दुःखानां साक्षी अपि असौ अजायत। प्रधानमंत्री श्रीनरेन्द्रमोदी अद्य भोपालस्य नवविकसितस्य रानी कमलापति रेलस्थासनस्य अपि उद्घाटनं कृतवान्। स्थासनम् इदं पूर्वं हबीबगंज रेलस्थासनत्वेन अभिज्ञायते स्म। विश्वस्तरीये एतस्मिन् रेलस्थासने यादृश्यः सुविधाः उपपादिताः सन्ति तादृश्यः सुविधाः अन्ताराष्ट्रिय विमानपत्तनेषु उपलब्धाः भवन्ति। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धः भविष्यति। सर्वोच्चन्यायालयेन अद्य केन्द्रप्रशासनं निर्दिष्टं यत् राष्ट्रियराजधानीक्षेत्रे प्रदूषणस्य अल्पीकरणस्य उपायेष् चर्चायै श्वः राज्याणाम् अन्याभिकरणानां च आपत्कालिकम् उपवेशनम् आकारयेत् इति। न्यायालयः उक्तवान् यत् सः बुधवासरे अस्मिन् विषये अग्रे वादश्रवणं करिष्यति। न्यायालयेन इदम् अपि निर्दिष्टं यत् केन्द्रं राज्यशासनानि च दिल्ल्याः राष्ट्रियराजधानीक्षेत्रस्य च निजकर्मकरान् गृहतः एव कार्यं कर्तुम् अनुमत्यर्थं विचारविमर्शं कुर्युः। प्रदूषणम् अल्पीकर्तुं कृषकाः पराली इति धान्यत्रीणानां प्रज्वालनं नैव कर्तुम् अपि निवेदनीयाः। न्यायालयः दिल्ल्याः 17-वर्षीयस्य छात्रस्य आदित्य दुबे इत्यस्य राजधान्यां वायुप्रदूषणस्य विवर्धमानस्तरसम्बद्ध याचिकायां वादश्रवणं करोति। अतः पूर्वं केन्द्रप्रशासनेन न्यायालयः सूचितः आसीत् यत् राष्ट्रियराजधानी क्षेत्रे वायुप्रदूषणम् अल्पीकर्तुं लॉकडाउन इति पूर्णपिधानम् एव कठोर पादक्षेपः भविष्यति। प्रशासनेन उक्तं यत् वाहनानां यातायातार्थं समविषम योजना राजधान्यां ट्रक इति भारवाही यानानां प्रवेश प्रतिबन्धश्च केचन अन्ये उपायाः भवितुम् अर्हन्ति। विश्वप्रसिद्धस्य संस्कृत महाकवेः आचार्यस्य सत्यव्रतशास्त्रिणः निधनं ह्यः जातम्। महामहोपाध्यायः आचार्य सत्यव्रतशास्त्री पद्मभूषणेन, पद्मश्रिया, साहित्याकादमी पुरस्कारेण, राष्ट्रपति सम्मान प्रमाणपत्रेण, ज्ञानपीठ पुरस्कारेण च अलंकृतः वरिष्ठः 92-वर्षीयः संस्कृत विद्वान् आसीत्। सम्पूर्णेन अपि संस्कृत साहित्य जगता तस्मै श्रद्धाञ्जलयः प्रदीयन्ते। गृहमन्त्रिणा अमितशाहेन ट्वीट सन्देशे लिखितं यत् संस्कृतस्य मूर्धन्य विदुषा पण्डितस्य सत्यव्रतशास्त्रिणा स्वकीयेन अश्रान्त पुरुषार्थेण सम्पूर्णे विश्वे संस्कृतभाषायाः प्रचार प्रसारं लोकप्रियं च कर्तुम् अविस्मरणीयं योगदानं प्रदत्तम्। तस्य स्वर्गवासेन संस्कृतस्य एकस्य युगस्य अवसानम् अभवत्। प्रसिद्धेन इतिहासकारेण छत्रपति शिवाजी महाराज्ञः ऐतिह्यविदां प्रमुखेण च बलवन्त मोरेश्वरेण यः हि शिवशाहिर बाबा साहिब पुरन्दरे इति रूपेण प्रसिद्ध आसीत् तेन अद्य प्रातः पुणे नगर्याम् अन्तिमः श्वासः गृहीतः। एषः 99-वर्षीयः आसीत्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अस्य निधने शोकः व्यक्तीकृतः। स्वकीये सन्देशे श्रीमोदिना उक्तं यत् श्रीशिवसाहिर बाबा साहिब पुरन्दरे वर्यस्य निधनेन इतिहास संस्कृत्योः जगति अपूरणीया क्षतिः जाता। ऑस्ट्रेलिया दलेन न्यूजीलैंड दलं अष्टभिः क्रीडकैः पराजित्य स्वीया प्रथमा 20-प्रति20 इति क्रिकेट विश्व चषकीय स्पर्धा विजितास्ति। दुबई क्रीडांगणे न्यूजीलैंड दलेन प्रथमं क्रीडता निर्धारितेषु 20 कन्दुकक्षेप चक्रेषु क्रीडक चतुष्टयस्य हानौ 270+100 धावनांका समर्जिता। ऑस्ट्रेलिया दलेन लक्ष्यमिदं अवशिष्टेषु 7 अधिगतम्। मिचेल मार्शः स्पर्धा क्रीडकः घोषितः।
इति वार्ताः।